तुजीभिः संयन्तु तदा द्विपदायाश्च चतुःपदाश्च षट्पदाः द्विच्छन्दायाश्च षट्छन्दाः सूचीभिः संयन्तु तदा सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयाः सप्तदैव्याः पूर्वेषाम् पन्थामनुदश्यधीरा पन्वारिभिरेरथ्यो नरश्मिन्न जज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमम् ज्योतिषाञ्ज्योतिरेकन्तम् मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जग्ने कृण्वन्ति स्मेदते कुटीराः जदपूर्वम् चक्षमन्ताः प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु जगज्ञानमुदचेतो हृदिश्च ज्योतिरन्तरमृतम् प्रजासु यस्मान्नमृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृते न सर्वं येन यज्ञस्तायते सप्तभूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् सामजोऽङ्गे यस्मिन् प्रतिष्ठिता रचनाभाविमानाः यस्मिन् स्थितं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारतिरस्मानि वजन्मनुषान्ते नीयते तेषु बिम्बाजिन इव प्रतिष्ठं जलनिरन्तविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षा पुरुषः